अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। देशेन आप्तानि 4 नूतनानि वन्दे भारत इत्याख्यानि रेलयानानि। प्रधानमन्त्री वाराणसीतः रेलयानानि एतानि हरितध्वजप्रदर्शनपुरस्सरं प्रवर्तितवान्। इतः पश्चात् प्रधानमन्त्रिणा उच्चतमन्यायालये विधिसाहाय्यप्रदानतन्त्रशक्तीकरणम् इत्येतस्य सम्मेलनस्य उद्घाटनमपि कृतम्। तेन उक्तं समयबद्धः न्यायः एव सामाजिकन्यायः इति। प्रधानमन्त्री मोदी उत्तराखण्ड राज्य संघटनस्य रजत जयन्त्युत्सवे अद्य भागं गृह्णीयात्। देहरादून नगरे 40,100,000,000 अपि अधिकरूप्यकसमन्वितानां विकासपरियोजनानां शिलान्यासादिकम् उद्घाटनं समारम्भं च कुर्यात् प्रधानमन्त्री। बिहार विधानसभा निर्वाचनवर्तिनः 22,100,000 द्वितीयचरणस्य कृते अद्य सायं यावत् निर्वाचनकोलाहलः भवेत् अवसितः। प्रधानमन्त्रिणा आर्जेडी इत्येतदलमाक्षिप्तं यत् अराजकप्रशासनावलम्बिनः युवभ्यः हिंसाद्यर्थं भुशुण्डिं प्रदातुमीहन्ते इति। तावदद्य सर्वाणि अपि दलानि पूर्णशक्त्या स्वप्रचारार्थं भवेयुः संलग्नानि। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य अंगोलादेशस्य राष्ट्रपतिं जोआओ लोरेंको इत्येतं सम्मिल्य द्विपक्षस्तरीयं संवादं साधयेत्। एतस्मिन् संवादविशेषे कृषिः, ऊर्जा, वाणिज्यं, निवेशः प्रविधिः, रक्षा, आधारभूतसंरचना इत्येतानि क्षेत्राणि भजेयुः प्रामुख्यम्। अथ शत्रुञ्जय क्रीडायाः ऐषमः फिडे वर्ल्ड कप इत्याख्य प्रतियोगितातः विश्वविजेता डी गुकेश इत्यसौ बहिर्भूतः। तावत् 4 भारतीयाः क्रीडकाः अर्जुनः, प्रज्ञानानन्दः, हरिकृष्णः, प्रणवः च प्रतियोगितायाः एतस्याः चतुर्थे चक्रे प्रविष्टाः। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी ह्यः वाराणसी नगरतः 4 नवीनानां वन्दे भारत एक्सप्रेस इत्याख्यानां रेलयानानां हरितध्वजप्रदर्शनपुरस्सरं प्रवर्तनं विहितवान्। बनारस खजुराहो, लखनऊ सहारनपुर, फिरोजपुर दिल्ली, एर्नाकुलम बेंगलुरु इत्येतेषु 4 मार्गेषु एतानि 4 नूतनानि रेलयानानि साम्प्रतं प्रचलिष्यन्ति। एतानि अपेक्षया द्रुतगतिकानि रेलयानानि यात्रागतं समयम् इतोपि न्यूनीकरिष्यन्ति। तावत् प्रधानमन्त्री नरेन्द्र मोदी वन्दे भारत एक्सप्रेस इत्यत्र यात्रारतैः बालकैः सह संवादमपि साधितवान्। आज वंदे भारत, नमो भारत और अमृत भारत जैसी ट्रेनें भारतीय रेलवे की अगली पीढ़ी की नींव तैयार कर रही है। ये भारतीय रेलवे को ट्रांसफॉर्म करने का एक पूरा अभियान है। वंदे भारत भारतीयों की, भारतीयों द्वारा, भारतीयों के लिए बनाई हुई ट्रेन है, जिस पर हर भारतीय को गर्व है। स्वसंबोधनक्रमे प्रधानमन्त्री प्रतिपादितवान् यत् अद्य तीर्थस्थानानि अपि वन्दे भारत इत्याख्य विशिष्ट रेलयान परिचालनेन सह संयुक्तानि जायमानानि सन्ति इति। तेन उक्तं यत् भारतस्य रिक्तरूपाणि नगराणि देशस्य विकासप्रतीकभूतानि विधातुम् एतत् महत्त्वपूर्णं सोपानस्वरूपमस्ति इति। बीते 11 वर्षों में यूपी में हुए विकास कार्यों ने तीर्थाटन को एक नए स्तर पर पहुंचा दिया है। पिछले साल बाबा विश्वनाथ के दर्शन के लिए 11 करोड़ श्रद्धालु काशी आए थे। अयोध्या में राम मंदिर के निर्माण के बाद
6 करोड़ से ज्यादा लोग रामलला के दर्शन कर चुके हैं। यूपी की अर्थव्यवस्था को इन श्रद्धालुओं ने हजारों करोड़ रुपए का लाभ पहुंचाया है। ह्यः राष्ट्रीय विधिक सेवा दिवसावसरे प्रधानमन्त्रिणा उच्चतमन्यायालये विधि साहाय्य प्रदानतन्त्र शक्तीकरणम् इत्येतस्य सम्मेलनस्य उद्घाटनं कृतम्। तेन तत्र स्वसम्बोधनक्रमे उक्तं यत् वस्तुतः समयबद्धः न्यायः एव सामाजिकन्यायः इति प्रख्यापितः भवति इति। प्रधानमन्त्री मोदी उत्तराखण्ड राज्य संघटनस्य रजत जयन्त्युत्सवे अद्य भागं गृह्णीयात्। असौ देहरादून नगरे 40,000-तः अपि अधिकरूप्यकसमन्वितानां विकासपरियोजनानां शिलान्यासादिकम् उद्घाटनं समारम्भं कुर्यात् इति अवधातव्य तथ्यम्। बिहार विधानसभा निर्वाचनवर्तिनः 22,100 द्वितीयचरणस्य कृते अद्य सायं यावत् निर्वाचनकोलाहलः अवसितः भवेत्। प्रधानमन्त्रिणा आरजेडी इत्येतत् दलम् आक्षिप्तं यत् अराजकप्रशासनावलम्बिनः युवभ्यः हिंसाद्यर्थं भुशुण्डिं प्रदातुमीहन्ते इति। तावत् अद्य सर्वाणि अपि दलानि पूर्णशक्त्या स्वस्वप्रचारार्थं संलग्नानि भवेयुः। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः तत्र अंगोलादेशे भव्यं स्वागतं जातम्। तावदसौ अंगोलादेशस्य राष्ट्रपतिं जोआवो लोरेंको इत्येतं सम्मिल्य अद्य द्विपक्षस्तरीयं संवादं साधयेत्। एतस्मिन् संवादविशेषे कृषिः, ऊर्जा, वाणिज्यं, निवेशः, प्रविधिः, रक्षा, आधारभूतसंरचना इत्येतानि क्षेत्राणि प्रामुख्यं भजेयुः। उच्चतमन्यायालयेन शैक्षणिकसंस्थानानां, चिकित्सालयानां, लोकयानस्थानकानां, रेलस्थात्राणां च परिसरेभ्यः सर्वान् इत्वरान् शुनकान् अपसारयितुम् आदेशः अचिरादेव प्रदत्तः। शीर्षन्यायालयेन इतोपि स्पष्टीकृतं यत् सूच्यौषधीकरणस्य अथ वन्धीकरणप्रक्रियायाः अनन्तरम् एते शुनकाः एतादृशेषु क्षेत्रेषु पुनः न प्रेषणीयाः इति। तावदेतस्मिन् सन्दर्भे सर्वैः राज्यैः अथ केन्द्रशासितप्रदेशैः समं राष्ट्रियराजमार्गप्राधिकरणेभ्यः, नगरनिकायेभ्यः च इतोपि एकः अन्यः कठोरादेशः प्रदत्तं गतः, यन्माध्यमेन सुनिश्चितं स्यात् यत् राष्ट्रियराजमार्गेभ्यः, राज्यस्तरीयराजमार्गेभ्यः, अन्येभ्यः च मार्गेभ्यः इत्वरशुनकानाम् अपसारणं भवेत् इति। 56तमस्य भारतीय अन्ताराष्ट्रिय चलच्चित्रमहोत्सवस्य आयोजनं गोवा नगरे भवेत्। इफ्फी इत्येतस्य 56तमे संस्करणे 81 देशानां 40 चलच्चित्राणि प्रदर्शितानि भवेयुः। ऐषमः शीर्षस्थानानां चलच्चित्रमहोत्सवानां पुरस्कारविजेतृरूपं सम्मानम् अवाप्तानि चलच्चित्राणि अपि अत्र प्रथमवारं भारते प्रदर्शितानि भवेयुः। ध्यातव्यमेतत् यत् 25तः अपि अधिकेभ्यः देशेभ्यः 200तः अपि अधिकाः प्रतिनिधयः एतस्मिन् चलच्चित्रमहोत्सवे भागं गृह्णीयुः। एतस्मिन् विषये डॉक्टर एल मुरुगन इत्यसौ अवदत् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे नारीशक्ति अभियानस्य अन्तर्गतं चलच्चित्रक्षेत्रं समेत्य प्रत्येकस्मिन् क्षेत्रे एव वस्तुतः महिलाः उन्नतिं कुर्वन्ति। असौ सहैव अवदत् यत् एकं भारतं श्रेष्ठं भारतम् इत्येतस्य उपक्रमस्य अन्तर्गतं CBFC इत्येतत् अभिकरणम् इदानीं बहुभाषीयप्रमाणपत्राणि अपि प्रदास्यति इति। Our Honorable Prime Minister Shri Narendra Modi ji's vision, Nari Shakti. So this year, almost 50 women film directors, they directed 50 women directors, they directed the films. Almost these 50 films are screened there, is going to screen. And we want to give an equal opportunity. For that, the women directors, this festival is encouraging them, and 50 women directors are identified. सूचना प्रसारण मंत्रालयस्य सचिवः संजय जाजू इत्यसौ अवदत् यत्
षट्पञ्चाशत्तमः भारतीय अन्ताराष्ट्रिय चलच्चित्रमहोत्सवः वस्तुतः भारतीय चलच्चित्रजगतः वर्धमानायाः वैश्विकलोकप्रियतायाः प्रतीकभूतः अस्ति इति। सहैव असौ न्यरूपयत् यत् एतस्मिन् वर्षे ऑस्ट्रेलियादेशस्य चलच्चित्रगृहेषु भारतीयचलच्चित्राणि असाधारणरीतिकम् उत्तमं प्रदर्शनम् अकुर्वन्, येन भारतीयचलच्चित्रस्य वर्धमाना राष्ट्रान्तरीया मान्यता अथ समीचीनदिशि वृद्धिः च स्पष्टा जाता अस्ति। The 56th International Film Festival of India is going to be another trailblazing year. We are trying to bring the glory back to the International Film Festival of India. This year, Indian films in Australian box office made more money than Hollywood films in Australia. And I think that's the way to go. चलच्चित्राणां निर्माता निर्देशकः च शेखर कपूरः वदत् यत् चलच्चित्रमहोत्सवेषु विविधाः संस्कृतयः समाविष्टाः परिलक्ष्यन्ते। वयं परस्परं विचाराणां संविभाजनं कुर्मः। चलच्चित्रमहोत्सवानाम् उद्देश्यमात्रमेतत् यत् अस्माकं कथाः श्रेष्ठजगता सह संविभाजिता भवेयुः। असौ अवदत् यत् वयं शान्तिपूर्णं राष्ट्रं, शान्तिपूर्णं समाजं, शान्तं च जगत् प्रति अग्रेसराः भवामः इति। Why is storytelling important? Because when we share stories, we understand each other. When you come and you see films from all over the world and from within India, and this question of diversity and inclusiveness is so real, because you're coming there and you're watching films made by people who belong to a different culture, and they're telling you a different story. And so the idea that if everybody can tell each other their stories, we are going to be a much more peaceful nation, we're going to be a much more peaceful society, we're going to be a much more peaceful world. We have to keep on doing, because that's what film festivals are meant for. संस्कृतप्रियाः दर्शकाः अद्य प्रभृति पुनरपि वार्तावल्याः पुनः प्रसारणं भवन्तः सर्वे प्रातः 7:30 द्रष्टुं शक्नुवन्ति इति वयं सर्वान् सविनयं स्मारयामः। तावत् एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।